श्री गणेशाय नमः। अथ श्री हनुमत् अष्टोत्तर शतनाम स्तोत्र। ओम हनुमान अंजनासूनुर धीमान केसरी नंदनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीव सचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि संनुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषीदद्भूमितनय अर्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता विक्षतारिस्तृणीकृतदशाननः कुल्याकल्पमहाम्भोधिः प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिसाध्वसनाशनः अस्त्रावध्यो राक्षसारिसेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालीसूनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भत्सिताक्षरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छ्लिष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुर्वाङ् महात्मा मातरिस्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मी ज्ञानदो वत्सलो वशी वशीकृताखिलजगत् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृद्विभुः अनुकम्पानिधिः पम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहत रामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो चेता जानकी शोकनाशनः जानकी राम साहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्वक्तो रामायणकथादृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत्तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति। श्री हनुमद्देवार्पणमस्तु। हनुमान अंजनासूनुर धीमान केसरी नंदनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीव सचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि संनुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्यप्रहर्षकः
रावणाकम्प्य सौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषीदद्भूमितनय अर्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्षतारिस्त्रिणीकृतदशाननः कुल्याकल्पमहाम्भोधिः प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिसाध्वसनाशनः अस्त्रावध्यो राक्षसारिसेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालीसूनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भत्सिताक्षरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छ्लिष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुर्वाङ् महात्मा मातरिस्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मी ज्ञानदो वत्सलो वशी वशीकृताखिलजगत् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृद्विभुः अनुकम्पानिधिः पम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहत रामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो चेता जानकी शोकनाशनः जानकी रामसाहित्यकारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्वक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठितस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति। श्री हनुमद्देवार्पणमस्तु। हनुमान् अंजनासूनुर्धीमान् केसरीनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषीदद्भूमितनय अर्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्षतारिस्त्रिणीकृतदशाननः कुल्याकल्पमहाम्भोधिः प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः
जम्बुमालीरिपुरजम्भ वैरिसाध्वसनाशनः अस्त्रावध्यो राक्षसारिसेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालीसूनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भत्सिताक्षरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छ्लिष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुर्वाङ् महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मी ज्ञानदो वत्सलो वशी वशीकृताखिलजगत् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृद्विभुः अनुकम्पानिधिः पम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहत रामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्वक्तो रामायणकथादृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति। श्री हनुमद्देवार्पणमस्तु। हनुमान् अञ्जनासूनुर्धीमान् केसरीनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषीदद्भूमितनय अर्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता विक्षतारिस्तृणीकृतदशाननः कुल्याकल्पमहाम्भोधिः प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिसाध्वसनाशनः अस्त्रावध्यो राक्षसारिसेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालीसूनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भत्सिताक्षरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छ्लिष्टविप्रग्रहः
अर्जुनध्वजवासी च तर्जिता शरनायकः महान् महामधुर्वाङ् महात्मा मातरिस्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मी ज्ञानदो वत्सलो वशी वशीकृताखिलजगत् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृद्विभुः अनुकम्पानिधिः पम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहत रामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो चेता जानकी शोकनाशनः जानकी राम साहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्वक्तो रामायणकथादृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति। श्री हनुमद्देवार्पणमस्तु। हनुमान् अंजनासूनुर्धीमान् केसरीनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषीदद्भूमितनय अर्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता विक्षतारिस्त्रिणीकृतदशाननः कुल्याकल्पमहाम्भोधिः सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिसाध्वसनाशनः अस्त्रावध्यो राक्षसारिसेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालीसूनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्त्सिताक्षरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छ्लिष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिता शरनायकः महान् महामधुर्वाङ् महात्मा मातरिस्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मी ज्ञानदो वत्सलो वशी वशीकृताखिलजगत् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा
भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृद्विभुः अनुकम्पानिधिः पम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहत रामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जन सुखप्रदः बहुयोजन गन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्वक्तो रामायणकथादृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत्तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति। श्री हनुमद्देवार्पणमस्तु। हनुमान् अंजनासूनुर् धीमान् केसरीनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि संनुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विसीदद्भूमितनय अर्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता विक्षतारिस्तृणीकृतदशाननः कुल्याकल्पमहाम्भोधिः प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिसाध्वसनाशनः अस्त्रावध्यो राक्षसारिसेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालीसूनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भत्सिताक्षरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छ्लिष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुर्वाङ् महात्मा मातरिस्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मी ज्ञानदो वत्सलो वशी वशीकृताखिलजगत् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृद्विभुः अनुकम्पानिधिः पम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहत रामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जन सुखप्रदः बहुयोजन गन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्वक्तो
रामायणकथादृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति। श्री हनुमद्देवार्पणमस्तु। हनुमान अंजनासूनुर्धीमान् केसरीनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि संनुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषीदद्भूमितनय अर्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता विक्षतारिस्तृणीकृतदशाननः कुल्याकल्पमहाम्भोधिः प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिसाध्वसनाशनः अस्त्रावध्यो राक्षसारिसेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालीसूनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भत्सिताक्षरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छ्लिष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुर्वाङ् महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मी ज्ञानदो वत्सलो वशी वशीकृताखिलजगत् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृद्विभुः अनुकम्पानिधिः पम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहत रामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्वक्तो रामायणकथादृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति। श्री हनुमद्देवार्पणमस्तु। हनुमान अंजनासूनुर्धीमान् केसरीनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः
ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि संनुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषीदद्भूमितनय अर्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता विक्षतारिस्त्रीणीकृतदशाननः कुल्याकल्पमहाम्भोधिः सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिसाध्वसनाशनः अस्त्रावध्यो राक्षसारिसेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालीसूनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भत्सिताक्षरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छ्लिष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुर्वाङ् महात्मा मातरिस्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मी ज्ञानदो वत्सलो वशी वशीकृताखिलजगत् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृद्विभुः अनुकम्पानिधिः पम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहत रामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी रामसाहित्यकारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्वक्तो रामायणकथादृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति। श्री हनुमद्देवार्पणमस्तु। हनुमान् अंजनासूनुर्धीमान् केसरीनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि संनुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषीदद्भूमितनय अर्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता विक्षतारिस्त्रीणीकृतदशाननः
कुल्याकल्पमहाम्भोधिः सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहत लक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिसाध्वसनाशनः अस्त्रावध्यो राक्षसारिस् सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालीसूनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भत्सिताक्षरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छ्लिष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुर्वाङ् महात्मा मातरिस्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मी ज्ञानदो वत्सलो वशी वशीकृताखिलजगत् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृद्विभुः अनुकम्पानिधिः पम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहत रामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्वक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत्तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति। श्री हनुमद्देवार्पणमस्तु। रावणाकम्प्य सौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषीदद्भूमितनय अर्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्षतारिस्त्रिणीकृतदशाननः कुल्याकल्पमहाम्भोधिः सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहत लक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिसाध्वसनाशनः अस्त्रावध्यो राक्षसारिस् सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालीसूनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भत्सिताक्षरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छ्लिष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुर्वाङ् महात्मा मातरिस्वजः मरुन्नुतो महोदार
गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मी ज्ञानदो वत्सलो वशी वशीकृताखिलजगत् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृद्विभुः अनुकम्पानिधिः पम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहत रामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो चेता जानकी शोकनाशनः जानकी राम साहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्वक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठितस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति। श्री हनुमद्देवार्पणमस्तु। हनुमान् अंजनासूनुर्धीमान् केसरीनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि सन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुटभक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषीदद्भूमितनय अर्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता विक्षतारिस्तृणीकृतदशाननः कुल्याकल्पमहाम्भोधिः सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिसाध्वसनाशनः अस्त्रावध्यो राक्षसारिसेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालीसूनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भत्सिताक्षरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छ्लिष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुर्वाङ् महात्मा मातरिस्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मी ज्ञानदो वत्सलो वशी वशीकृताखिलजगत् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृद्विभुः अनुकम्पानिधिः पम्पा
तीरचारी प्रतापवान् ब्रह्मास्त्रहत रामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जन सुखप्रदः बहुयोजन गन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्वक्तो रामायणकथादृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिः सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति। श्री हनुमद्देवार्पणमस्तु।